ॐ श्री गणेशाय नमः। नारद उवाच प्रणम्य शिरसा देवम् गौरीपुत्रम् विनायकम् भक्तावासम् स्मरेन्नित्यम् आयुः कामार्थसिद्धये। प्रथमम् वक्रतुण्डम् च एकदन्तम् द्वितीयकम् तृतीयम् कृष्णपिङ्गाक्षम् गजवक्त्रम् चतुर्थकम् लम्बोदरम् पञ्चमम् च षष्ठम् विकटमिव च सप्तमम् विघ्नराजेन्द्रम् धूम्रवर्णम् तथाष्टमम् नवमम् भालचन्द्रम् च दशमम् तु विनायकम् एकादशम् गणपतिम् द्वादशम् तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यः पठेन्नरः न च विघ्नभयन्तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यान् धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद् गणपति स्तोत्रम् षड्भिर्मासैः फलम् लभेत् संवत्सरेण सिद्धिम् च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे शङ्कटनाशनम् गणेशस्तोत्रम् सम्पूर्णम्।